मार्गदर्शनेन प्रेरणया चिन्तनेन अधुना यत् कार्यम् अस्माभिः अवलोक्यते तत्र बीजरूपाः ते आसन्। तेषाम् अद्य पुण्यतिथिः वर्तते। अतः तेभ्यः शास्त्रीवर्येभ्यः वयं श्रद्धाञ्जलि पुष्पाणि समर्पयामः सादरम्। ते यत्र कुत्रापि स्युः तेषां मानसिकी उपस्थितिः अत्र विद्यते इति मत्वा तेषां चरणारविन्दयोः अस्माकम् इमानि भावपुष्पाणि सन्ति। एतैः भावपुष्पैः ते सदा कार्यरताः एव आसन्, मया तु अवलोकिताः।
प्रायः नवनवतितमे वर्षेपि कार्यरताः 99 तदानीमपि ते कार्यरताः स्वकीयपरिसरे ब्रह्मश्री संस्कार महाविद्यालये तस्मात् महाविद्यालये छात्राः अत्र पञ्च उपस्थिताः तेषां प्राचार्याः अपि उपस्थिताः सन्ति ते विहरन्तः स्म यत्र कुत्रापि किमपि स्यात् विद्युदादिकं विद्युद्गोलकमिति प्रचलति स्म विना कार्यं विना प्रयोजनं ते स्वयं तत्कार्यं सम्पादयन्ति स्म तादृशाः कार्यनिष्ठाः वरिष्ठाः ज्येष्ठाः एवं अनुशासनं किं नाम अनुशासनम् अनुशासनकर्मनिरताः यत्कार्यं यस्मिन् समये प्रारब्धव्यं तत्कार्यं तस्मिन्नेव क्षणे प्रारब्धं स्यादिति ते चिन्तयन्ति स्म एवं च यत्कार्यं यस्मिन् समये पूर्णं करणीयं तस्मिन्नेव क्षणे पूर्णं करणीयं ये एतन नियमाः अनुशासनस्य आत्मानुशासनम् कथनात् पूर्वं मया एव आचरणीयं भवति ततः भवतां मनसि ते विचाराः समागच्छन्ति तेषां पालनं क्रमशः भवति आत्मनः एव प्रारब्धव्यं भवति यत्किञ्चित् वयं वदामः तत् केवलं भाषणे मास्तु व्याख्याने मास्तु अस्माकं जीवने आगच्छति तादृशं चरितार्थं जीवनं येषाम् आसीत् ते दयाभाई करुणाशंकर पंचोली महोदयाः विश्वस्तवर्याः तेषां पुण्यतिथौ वयं श्रद्धाञ्जलिकुसुमानि समर्पयामः तेषां मनसि स्मरणं कुर्मः तेषां जीवने यद् आसीत् कार्यरूपं यद् एकी अवलोकितं तत् सर्वम् अस्माकं जीवनेपि समागच्छतु इति अस्मदीया एषा विनम्रा भगवद्चरणारविन्देषु प्रार्थना जीवनं चरितार्थं कदा भवति यदा वयं तत् सर्वं जीवने आचरयामः तदा बहूनि भाषणानि कृत्वा किमपि सिद्धं भवति वक्तारः बहवः सन्ति श्रोतारोपि सन्ति किन्तु यद् उक्तं तत् अस्माकं जीवने अस्ति किञ्चित् लेशमात्रमपि अस्ति चेत् तर्हि तत् सार्थकम् अन्यथा किं भवेत् उक्त्वा गताः यदुक्तं भवद्भिः श्रुतं सर्वे गताः सर्वे स्वे स्वे कर्मणि निरताः भगवद्गीतायाम् एकं वचनमस्ति स्वकर्मणि निरताः सिद्धिर्विन्दन्ति मानवाः स्वे स्वे कर्मभिरताः स्वकर्मणा तमभ्यर्च्य सिद्धिर्विन्दति मानवः मानवः सिद्धिर्विन्दति किन्तु स्वकर्मणा कर्माणि कृत्वा एव सिद्धेः प्राप्तिः न अन्यथा वचनैः न भवति उद्यमेन हि सिद्ध्यन्ति कार्याणि न भवन्ति वयम् उच्चाः मनोरथाः उन्नताः मनोरथाः अस्माकं भवन्ति तेषां पूर्तिः उद्यमेनैव भवति पुरुषार्थेनैव भवति परिश्रमे नैव जायते तादृशाः परिश्रमशीलाः एवमपि तस्याः संस्थायाः मूलरूपाः मूलं तत्र भवन्तः श्रीपाद दामोदर श्री सातवलेकर ब्रह्मर्षिरूपाः तेषां साहित्यं विपुलमस्ति अत्र ग्रन्थागारोपि विद्यते अवलोकनीयमस्ति प्राचीनतमानां प्रथानां हस्तलिखितप्रथानां यत् कार्यम् अत्र संरक्षितमस्ति तेषामपि बहु संशोधनात्मकं कार्यम् अधुनापि अवशिष्टम् अस्ति तत् अस्माकम् उत्तरदायित्वमस्ति PhD मध्ये विद्यावारिधि मध्ये एते विषयाः ग्रहणीयाः येषां संशोधनात्मकं कार्यम् अधुनापि अवशिष्टम् अस्ति तेषाम् उद्धारः करणीयः प्राचीनग्रन्थानाम् उद्धारः करणीयः
तदपि अस्माकम् उत्तरदायित्वं महर्षीणां यत् कार्यम् अवशिष्टं कार्यं समाप्तं न कृत्वा ते गताः अकृत्वा वा गताः तेषां यत् कार्यम् अवशिष्टं तत् अस्माभिः पूरणीयं रक्षणीयं चिन्तनीयं संशोधनात्मकं कार्यं तद्विषये करणीयं भवति। एतादृशं तेषां पुण्यश्लोकानां महापुरुषाणां पुण्यतिथि निमित्तं यत् श्रद्धापुष्पाणि समर्प्य वयम् अग्रे गच्छामः। अस्माकं कुन्तीस्तुतिविषये श्लोकत्रयं जातमस्ति, अधुना अग्रे गन्तव्यमस्ति। श्लोकेषु अव्ययपदानि उदन्तानाम् एवं समासानां विहङ्गावलोकनं कुर्वन्तः वयम् अग्रे गच्छेम इति अस्मदीयः मनोरथः वर्तते। तद् मनोरथपूर्त्यर्थं भवन्तः सहयोगिनः भवन्तु, सहकारिणः भवन्तु। यदि लेखनस्य आवश्यकता स्यात् तर्हि लेखनीय। समयानुसारं उग्रं शरणं गच्छ, सर्वभावेन मानव, तत्प्रसादात् परं ज्ञानं प्राप्स्यसि नात्र संशयः। गुरुणां गुरु गुगलास्तु गुरुणां गुरु वर्तते। यदि गतदिनेव जितेन्द्रमहोदयेन उक्तं यत् वयं संशोधनं कुर्मः, अयं श्लोकः कुत्र अस्ति, अस्मिन् ग्रन्थे चिन्तनमस्ति अस्माकं मनसि, तत् पूर्वं तु छात्रैः गूगल् माध्यमे तत् श्लोकं पद्यं वा निष्कास्य गुरवे दीयते। गुरवः पश्यन्तु अयं श्लोकः अस्मिन् ग्रन्थे अस्ति। तादृशी वैज्ञानिकता ज्ञानविज्ञानयोः समन्वयः अस्मिन् समये प्रवर्तते। अतः तस्यापि शरणं ग्रहणीयं, चिन्तनमपि करणीयं भवति। वयम् अग्रे गच्छामः। नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानां अन्तर्बहिरवस्थितं मायाजवनिकाच्छन्न मग्नाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नको नाट्यधरो यथा तथा परमहंसानां मुनीनाममलात्मना भक्तियोगविधानार्थं कथं पश्येम हि स्त्रियः। कृष्णाय वासुदेवाय देवकी नंदनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। एतादृशमेव पद्यं कृष्णाय वासुदेवाय हरे परमात्मने इति दशमस्कन्धस्य 17 अध्यायस्य 16 पद्यम् अस्ति। 10 16 यदि सम्पूर्णं भागवतं भवताम् अग्रे अस्ति चेत् अवलोकनीयम्। 10 नवभिः श्लोकैः राजभिः मृगैः
भगवतः श्रीकृष्णस्य स्तुति कृता वर्तते। अष्टमश्लोकादारम्भो भवति, षोडशे श्लोके पूर्णता भवति। कृष्णाय वासुदेवाय हरये परमात्मने। अत्र अस्ति देवकी नंदनाय। तो भगवान देवकी नंदनः, देवकीं नंदयति आनंदयति सुखयति इति देवकी नंदनः। नंदनः पुल्लिंगे, नंदी इति स्त्रीलिंगे, नंदिनी इति कन्या सुता। अहमिति वदेयं सुतानां सन्निधौ इदं व्याख्यानं जायते। सुतानां कन्यानां छात्राणामपि भवति स्त्रीलिङ्गे रमावत्, छात्रपुल्लिङ्गे रामवत्। रामरमयोः समन्वयः, भगवद्योः समन्वयः। शक्तिमतोः समन्वयः। शक्तिरूपा भवत्याः, शक्तिमन्तः इमे द्वयोः समन्वयः। समन्वयेनैव कार्यं सिद्ध्यते, नैकाकिना। एकाकिना किमपि कार्यं सिद्धं न भवति। चतुर्थी विभक्ते प्रयोगः। नमः स्वस्ति स्वधा लं वसन योगाच्च एकं सूत्रमस्ति। अर्थात नमः कृष्णाय नमः, गणेशाय नमः, हनुमते नमः, इंद्राय नमः, वानरे नमः, वरुणाय नमः, कुबेराय नमः, सूर्यदेवाय नमः, नारायणाय नमः, सरस्वत्यै नमः, शारदायै नमः, रमायै नमः, महालक्ष्मी नमः, गंगायै नमः, यमुनायै नमः, गोदावरी नमः। नमः अव्ययम् एतदिसेव अस्माभिः चिन्तनं कृतं। सर्वैः साकं संयुक्तं भवति प्रेम्णा तद् अव्ययम्। न केनापि साकं विरोधः। पुनः स्मारयामि, न केनापि साकं कश्चन विरोधः इति अव्ययम् अस्मान् शिक्षते। ग्रहणीयमस्ति, खगेभ्यः ग्रहणीयं, पशुभ्यः ग्रहणीयं, तेषां गुणानां ग्रहणं करणीयमस्ति। काकचेष्टा उपज्ञानं छात्राणां दर्शनमस्ति। काकचेष्टा इति काकस्य चेष्टा, तादृशी चेष्टा कुत्र किं भवति तत्सर्वम् अस्माकं मानसे भवतु। भगवद्ध्यानं करणीयमिति पक्षिणः गुणाः सन्ति, ते गुणाः ग्रहणीयाः सन्ति अस्माभिः। तदानीम् अस्मदीयं जीवनं सार्थकं सफलं च भवेत्, न अन्यथा। स्वाननिद्रा, यदा कुक्कुरः निद्राग्रहं करोति कश्चन ध्वनिर्भवति तदानीं सः जागृतः भवति। कः आगतः? अस्माभिः अवलोक्यते सः सुप्तः अस्ति, किन्तु सुप्तिः कीदृशी करणीया, शयनं कीदृशं करणीयं कुक्कुरवत्। अतः शुनः अपि गुणाः सन्ति, ते ग्रहणीयाः सन्ति। कुंभकर्णवत् निद्राग्रहणं न करणीयम्। छात्राणां परमो धर्मः। घण्टानादे जाते सति उत्थानं, शीतकाले उत्थानं बहु कष्टदायकं भवति। गुरवः समागच्छन्ति, उत्तिष्ठन्तु उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु इति श्लोकान् उच्चार्य गुरवः आगच्छन्ति स्म। अस्माकं छात्रावस्थायां तादृश इति अहं कथं स्मरामि। तिष्ठतु उत्तिष्ठ, एकवारम् आगच्छति उत्तिष्ठ, द्वितीयवारम् आगच्छति गुरौ मौक्तिकः छात्रः दण्डप्रहारः। यष्टिकायाः प्रभावः न यष्टिका गता छुरिका। अस्मदीयं जीवनं पश्यतु, छात्रावस्थायां किं किं भवति। यष्टिका निर्गता गुरोः हस्तात्, छात्राणां हस्ते किम् आगतं? छुरिका आगता। चतुर्थी विभक्ते प्रयोगः। नन्दगोपकुमारः, नन्दगोपस्य कुमारः। कुमारः भवति षड्वर्षात्मकः बालः कुमारः। यस्मिन् बालके मारस्य कामदेवस्य अवस्था नागता अस्ति कुत्सितः मारः इति
यस्मिन् कुमारः नन्दगोपकुमारः अतः वयं बाले वदामः बालकः अस्ति यत्किमपि वदति तत् क्षन्तव्यं बालः भगवत्स्वरूपः वर्तते इति कृत्वा यत्किमपि वदति योग्यायोग्यं तद् वयम् अस्माभिः क्षम्यते बालक છે પંચવર્ષાત્મકમાં ઉત્સિત મારે કામદેવ એમ કામદેવस्य પ્રવેશો ન જાતः સ કુમારી सा कुमारी नन्दगोपकुमाराय गोविन्दाय गाः विन्दति इति गोविन्दः गोशब्दस्य सप्तार्थाः भवन्ति गो એટલે ગાય બળદ વાણી इंद्रिय गति ज्ञानम गोवर्धन भगवान गोवर्धनधारी अस्ति गोवर्धन केवलं पर्वतस्य धारणं कृतम् इति भवन्तः मन्यन्ते चेत् इन्द्रियाणां धारणं वाक्धारणं गो इति वाक्धारणम् इन्द्रियाणां धारणं सप्ताहपर्यन्तं भगवता श्रीकृष्णेन गोवर्धनः धारितः अतः अस्माकं शरीररूपं गोवर्धनं भगवान् धारयति सप्तदिनपर्यन्तं नाम आजीवनं सहायकाय गोपालाः आसन् तस्मिन् समये अधुना अस्माकं सहायकाः के भवन्ति औषधं सहायकं भवति गोवर्धनधारणं शरीररूपं गोवर्धनं धारयितुम् औषधं व्यायामः आचरणम् इत्यादिकं सहायरूपं भवति गोवर्धन धारणे वाणी इंद्रिय गति ज्ञानम बलद गाय किरणम एक शब्द किरणम अंशु गोस्पति निहारमिव गोस्पति प्रथमसंज्ञायते यथा सूर्यस्य उदय भवति तदानीं निहारे झाक तस्य निष्कासनं भवति सूर्योदये सति झाकर्णे निहारे झाक या देखाय एकदम अत्यंतं निकटे स्थितोपि मानवः न अवलोक्यते यदा वयं ज्ञानं चालयामः तदानीं मध्ये निहारः भवति झाकः तर्हि अग्रे किमस्ति अस्माकं तद् द्रष्टुं वयं न शक्नुमः पडे હવે દૂર થઈ કોનાથી ગોસ્પતિ સૂર્યદેવ કિરણાનાં પતિ અંશુમાન सूर्य सहस्र नामावली में अंशुमान एक राजा पिता था अंशुमान दिलीप भगीरथ नवमस्कंदेय नंद गोप कुमार है नंदती इति नंदः नंद एव गोपः कर्मधारे समासः तस्य कुमारः उत्सितः मानः बालकः नंदनः पुत्रः वात्सल्यमूर्तिरूपः अस्ति आश्चर्य करोति माता अस्मभ्य पितापि अस्मभ्य आश्चर्य करोति अतः वत्सलः अस्ति गोविन्दाय नमो नमो नमः इति अभियानं नमः वयं भगवते किं दातुं शक्नुमः वागीशमिन्द्रे वदनीयमस्ति हे वागीश हे वाक्पते हे करुणासागर हे भक्तवत्सल हे भक्त मनोरथ पूरक वयं तुभ्यं किं दातुं शक्नुमः हम आपको क्या दे सकते हैं केवल नमस्कार नमनं वन्दनं चन्दनं वन्दनं एतद् वयमेव वयं दातुं शक्नुमः अन्यत् सर्वमपि भगवतः समीपे विद्यते किं वयं भगवते दक्षिणां दातुं शक्नुमः लक्ष्मी कलत्राय किमस्ति देयं स लक्ष्मीपति अस्ति अस्माकं समीपे विद्यमान लक्ष्मी स्वल्पा भगवत् समीपे स्वयं लक्ष्मी महाराज्ञी विराजते अतः किं दातुं शक्नुमः किं भूषणं कौस्तुभभूषणाय भगवतः कंठे कौस्तुभनामकः मणिः विभाति अतः वयं किं भूषणं किं अलङ्कारं दातुं शक्नुमः किम् आसनं दातुं शक्नुमः भगवान् गरुडासनः अस्ति किमासनं ते गरुडासनाय किं भूषणं
वागीशः वागीशः वाक् चतुर्विधा परा पश्यन्ति मध्यमा वैखरी वातः चातुर्विध्यं प्रोक्तं परावाणी मनसा साकं संयोगः परावाणी वैखरी तु वयं वदामः अस्माभिः या वाक् उच्यते सा वैखरी इति उच्यते कस्मिंश्चित् रोचते कस्मिंश्चित् न रोचते प्रकान्तिता वाणी अतः केवलं नमः वन्दनं नमनं एव भगवते समर्पणीयम् तेन किं भवति मनसः दानं करणीयं बुद्धेः दानं करणीयम् मय्येव मनः तत्स्व मयि बुद्धिं निवेशय एतद्वयं दातव्यमस्ति मनोबुद्ध्योः दानं भगवते करणीयम् अन्यत् किमपि न तत् त्यक्त्वा अन्यत् वयं किमपि दातुं न समर्थाः भवेम केवलं मनः बुद्धिश्च द्वयोः दानं मय्येव मनः तत्स्व मय्येव भगवान कथयति अर्जुनं प्रति मय्येव मनः मारा मन राख मयि बुद्धिं बुद्धिना प्रबन्धः कस्मात् जायते मनसः वा बुद्धेः कारणमस्ति प्रबन्धस्य उत्पत्तिः वाक्यां जायते मनोबुद्धिभ्यां तदेव भगवते समर्प्यते तर्हि न कोऽपि प्रबन्धः न कापि आपत्तिः न किमपि सङ्कटम् अस्माकं जीवने आगच्छति वाक्यां जो सर्वं जायते मन बुद्धिना कारणस्य मन एव मनुष्याणां कारणं बंधनं मनसा मुक्ति मनसा नमः पंकजनाभाय नमः पंकजमालिने नमः पुनः अपि नमः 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 चतुर्वारम् आगतमस्ति अतः चत्वारि अव्ययानि नमः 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 चतुर्विधा पुरुषार्थ धर्मार्थ काममोक्षाख्याः अतः चतुर्वारम् अव्ययपदं नमः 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 इति यस्मिन् यस्य नाभो पद्मं स्वपद्मनाभो तस्मै नमः यस्य चरणकमलं पद्मवद् विद्यते चरणारविन्दं चरणम् अतः चरणकमलेभ्यो नमः अंगे पंकजमालिने यस्य कंठे पंकजस्य पंकजानां वा अम्लानां पंकजां मालां देवी भागवते मार्कण्डे पुराणान्तर्गत दुर्गास्तोत्रसत्याम् अम्लां पंकजां मालां निर्मल पुष्पे रचिताया माला सा अम्लां अत्रापि पंकजमालिने पंकजानां कमलानां मालाधारणं यः करोति तस्मै भगवते नमः पंकजनेत्राय पंकजवदनेत्रं नयनं यस्य बहुव्रीहि समासः बहुव्रीहि समासे किं भवति अन्यपदप्रधानो बहुव्रीहिः एकं वाक्यं प्रतिधारणीयम् बहुनि वाक्यानि न धारणीयानि एकमेव एकं सद्विप्रा बहुधा वदन्ति एकम् अन्यपदप्रधानो बहुव्रीहि विशेषणरूपेण यदा वर्णनं क्रियते यदा शान्ताकारं भूरिशेन वयं श्लोकं वदामः यदि विशेषणानि वयं निष्कासयामः तर्हि केवलम् एकमेव पदम् अवशिष्टं जायते वन्दे विष्णुम् अन्य सर्वं किमस्ति विशेषणानि यानि सर्वाणि चतुर्दश विशेषणानि सन्ति शान्ताकारं भूरिशेन इत्यस्मिन् श्लोके विशेषणरहितं पद्यं न भवति गद्यमपि न भवति पद्यमपि न भवति एवं चम्पूकाव्यं गद्यपद्यमयं चम्पू इत्यभिधीयते गद्यपद्यात्मकं भवितुं नार्हति अतः विशेषणानाम् आवश्यकता अस्त्येव श्लोकरचनायाम् अन्यासामपि विभक्तीनाम् आवश्यकता अस्ति तद्वत् विशेषणरहितं पद्यं न भवति वन्दे विष्णु जातं कः कीदृशः शान्ताकारः एतादृशं विष्णुं वयं वदामः
વંદે કાઢ નાખો કાંઈ ન હોય વંદે વિષ્ણુ કે વિષ્ણુ વંદે अतः विशेषण पुरस्कृत्य अन्वेषणं स्वकस्य अन्वयः करणीयते तदानीम् एकं पद्यं स्मर्यते विशेषणं पुरस्कृत्य विशेष्यं तदनन्तरं कर्तृ कर्म क्रियायुक्तम् एतद् अन्वय लक्षणम् आटલું સમજી જાઓ તો શ્લોકस्य व्याख्या सरला भविष्यति विशेषणानि यानि अस्मिन् श्लोके सन्ति पदानि सन्ति पद्यानि सन्ति अस्मिन् पद्ये यानि विशेषणानि तानि पूर्वसापर्याणि कस्य विशेषणं ततः विशेष्य ततः कः कर्ता किञ्च क्रियापदं किञ्च कर्म तद् अनुरूपं वाक्यरचना करणीया एतस्य नाम किमस्ति अन्वयः एतद् अन्वय लक्षणम् अन्वयस्य सरला प्रक्रिया सा प्रक्रिया वयम् आचार्यपर्यन्तं यावत् पठामः तावत् इयं प्रक्रिया आवश्यकी अस्ति न अमुक बाबतो केवी છે કાયમી માટે છે કિં નામ અવ્યયમ કિં નામ વિશેષણમ કિં વિશેષ્યમ કે કૃદંતાઃ કતિ ચ ઇયन्तઃ एतत् सर्वमपि भाषार्थम् उपयुक्तमस्ति कस्य का विभक्तिः भवति विशेष्यं यल्लिङ्गे यद्वचने यस्यां विभक्तो तल्लिङ्गं तद्वचनं सात् विभक्ते विशेषणस्यापि विशेषण विशेष्यो संबंध समन्वय करणीयः पुल्लिङ्गे विशेष्यं तो विशेषणं पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे सुन्दरं पुस्तकमस्ति सुन्दरं पुस्तकं सुन्दरः ग्रन्थः सुन्दरा पुस्तिका पुस्तिका सुन्दरा वाक्यमेकमेव अर्थस्तु एकैव भवति त्रयाणां वाक्यानां किन्तु मध्ये मध्ये लिङ्गपरिवर्तनात् पुस्तकं सुन्दरं ग्रन्थः सुन्दरः पुस्तिका सुन्दरा एतावदेव धारणीयमस्ति सरलं संस्कृतं सरलं न कठिनम् आङ्ग्लभाषायां किमपि न ज्ञायते एकैव शब्दः यदि अस्माभिः उच्यते तस्य उच्चारणं भिन्नं भवति अर्थोऽपि भिन्नः भवति पीयूटी किम् उच्यते सीयूटी कोर्स है फर्स्ट जे के मेल पड़े एक वाक्य सीयूटी बोलो तो ओला पीयूटी बता फूड बोली नहीं का नाम सीयूटी में फूड नो आले एक नहीं तो माथा कुछ है फूड ने माथा को आया छूटछाट અહીંયા આપણે જેવું બોલાય એવું લખાય યાદૃશમ ઉચ્યતે તાદૃશમ લિખ્યતે યાદૃશમ લિખ્યતે તાદૃશ અર્થ એકસ્ય શબ્દસ્ય અર્થ એતાદૃશ ગદૈથી હાથી અત્ર અમેરિકામાં કહ્યું હાથી એલિફન્ટ કે એને કહેવાય યાદૃશમ લિખ્યતે યાદૃશમ ઉચ્ચાર્યતે લેખનस्य कौशल्यम उच्चारणस्य कौशल्यम विचारणस्य कौशल्यम त्रयाणां संगमः देव भाषायां એવું લખો એવું બોલો એવું લખો એવું વિચાર એવો જ પ્રગટ થાય કાંઈ ભેર પડે આવા કૂટને કૂટ કેને માતા તો પંકજ નેત્રાય ભગવતે નમઃ પંકજાંગળે નમઃ અંગ્રી એટલે પગ ચરણ પંકજવત કોમલઃ અંગ્રી યસ્ય પંકજાંગ્રી તસ્મૈ પંકજાંગળે હરયે अंग्री शब्द बोलेंगे चलती हरिवास घरे पहले राम हरि करी बहुत आवड़वा दिए रागल में जो है अग्रे गंतु में शक्नुमा शब्द ज्ञान बिना अग्रे गंतु में शक्नुमा तसलकायाम क्रियापद ज्ञान बिना वयम अग्रे गंतु मूलमस्ति बेसिक पायो પછી એક તમારે ક્યાં જોવાનું નહીં વાદ્યાદિ જોહોત્યાદિ दिवाली स्वादिदेव उदारीश्वर उदारीश्वर गणेशयादि આવી જે 10 પ્રકારો કેટલી માં એક સેકન્ડ થઈ પદ્ય નિમેષા બેન કરે એવો શ્લોકાનામ લકારામ સ્વર્ણમ જાતમ એક એક કરી ગયો કોપણ ત્યાં આમ એક ઉદાર બેગામ આમ ક્યારે કોણ આ થાય ધીરે ધીરે અગ્રે જતો ગયો શનિ બંધા શનિ પર્વત એક માં ના જાય શનિ વિદ્યા કરોડપતિ રાતમાં ન થવાય થઈ જાય તો રોડપતિ થતા વાર ન લાગે
ककार निर्गच्छति करोड़पति का ककार निर्गच्छति सह किं मार्गपति भवति मकान क्षेत्र હોય ને ઈ રોડ ઉપર કિંમત આવે ને પછી મૂલ્ય ભવતિ ક્ષેત્રસ્ય ભવનસ્ય મૂલ્ય માણસ રોડ ઉપર અસ્થિતિનું મૂલ્ય પછી માનવાનું રોડ ટચ तस्य मूल्यमधिकं क्षेत्रं स्यात् गृहं स्यात् प्रासादः स्यात् मानवेन मार्गे समागच्छति मार्गपति भवति इदानीं तस्य मूल्यं न भवति एतत् विचारणीयम् यथा ऋषिकेशफलेन देवकी कंसेन वृद्धातिचिरं सुधार्विता देवक्याः यत् कार्यं भगवता न कृतं तत् कार्यं भगवत्याः कुन्त्याः कृतं कुन्ती सहात्मजा विमोचिता पुत्रैः साकं कुन्ती विमोचिता देवकी विमोचिता एकाकिनी देवकी विमोचिता एकाकी वसुदेव विमोचिता किन्तु पुत्रैः साकं न विमोचिता हे ऋषिकेश ऋषिकाणाम् इन्द्रियाणाम् ईश्वरः इति ऋषिकेशः ऋषिकाणि इन्द्रियाणि ऋषिको अर्थः इन्द्रियोः ऋषिकाणाम् एकः गुडाकेशः भगवद्गीतायाम् एकः ऋषिकेशः गुडाकेशः परन्तपः कौन्तेय पाण्डुनन्दन इति अर्जुनस्य नामानि फाल्गुनः वामेन दक्षिणेन हस्तेन धनुषः अनुसन्धानं करोति द्वाभ्यामस्ताभ्यां तस्य एकं नाम अर्जुनस्य विद्यते किमस्ति ज्ञायते किमपि छात्रेषु विद्यमानेषु छात्रासु सव्यसाची सव्यं वामभागः वामेन हस्तेन धनुः सज्जते अनुसन्धत्ते इति सव्यसाची कश्चन द्वाभ्यामस्ताभ्यां लिखति तादृशः कश्चन प्रमोद नामकः पण्डितः अस्ति अस्माकं भारतदेशे जातः द्वाभ्यामस्ताभ्यां लिखति स्म भिन्न भिन्न એવું નહીં અહીં અલગ નહીં આ બે એક નહીં અહીં અલગ કાંઈ વયમ એકેન શ્રેણાભિ શુદ્ધમ લિખિતું ન શક્નુમઃ છે દશાત્મક એટલે કે સરહ અને શરહ ઊંધું પાડી દે શું જાય शरः बाणः सरः सरोवरः सकार सकारे भेदः यदि न ज्ञायते देवभाषायां संस्कृतभाषायाम् एतादृशी प्रणालिका प्रस्तुतिः विद्यते यद्यपि बहुनाधीशे तथापि स्वजनः स्वजनः आत्मीयजनः स्वजनः स्वजनः कुक्कुटवज्जनः कुक्कुटतुल्यजनः सुवजनः स्वकृत एक बार स्वकृत मलादिकम उदाहरण स्वजनो सूरः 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 दंत्य सकार दे लेवाना सूरः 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 देव सूरः सूर्य एक दंत्य सकार में रसोदी देव भेदा सूर सूरे सदा सूर सूरे सूता यमुना अतः सकार सकारो भेदः यदि निर्णयते अर्थस्य अनर्थः भविष्यति स्वजनस्य स्वजनः भविष्यति एतत् मास्तु अस्माकं जीवने प्रायः वयं संस्कृतं वदामः अहर्निशं चिन्तयामः ते अस्माकम् एतत् उत्तरदायित्वमस्ति सम्यक् लेखनीयं साधु लेखनीयं शुद्धं लेखनीयं यथा प्रयत्नः करणीयः यथा ऋषिकेश फलेन हे ऋषिकेश यथा अव्ययं च अव्ययम् एव अव्ययं मुहुः अव्ययं मुहुर्विपद्गणा न एकवारं विमोचिता
कुंती पुत्री सागम वारंवार विमोचिता लाक्षा भवने यदा अग्नि प्रज्वलितः जातः तदानीं रक्षिता भीमसेनस्य भोजने विषदानं जातं तदानीं रक्षिता वारंवार विपद्गणा विपदां गणः विपद्गणः समासः विपत्तीनां गणः समुदायः तस्मात् विपद्गणात् कष्टसमूहात् आपद्गणात् आपत्समूहात् वयं न एकवारं हे ऋषिकेश न एकवारं रक्षिता वयं वारंवारं रक्षिता रक्षिता मुहुः गोप्यपि कथयन्ति रक्षिता मुहुः तद्वत् अत्र कुन्त्यपि कथयति विपद्गणात् मुहुः वारंवारम् असकृत् वारंवारं पुनः पुनः अतः देवकी न रक्षिता सहात्मजा देवकी न रक्षिता अहं कुन्ती भेद नाथ त्वया वारंवारं रक्षिता पुत्रे साकं पाण्डवै साकं युधिष्ठिरादि पञ्चभिः पुत्रे साकं मम रक्षणं त्वया हे नाथ त्वया कृतं हे ऋषिकेश त्वया कृतं देवक्या रक्षणं केवलं देवक्या कृतं केवलं वसुदेवस्य कृतं तेषां पुत्राणां रक्षणं न कृतं षण्णां पुत्राणां नाशः कृतः कंसेन तदानीं तैः तेषां पुत्राणां रक्षा भगवता न कृता केवलं देवक्याः एव रक्षणं कृतम् अतः देवकीतः अहं श्रेष्ठा अहं श्रेष्ठा सहात्मजा विभो विमोचिता मुक्तिः कृता विमोचिता विमोचयति विमोचिता वृदन्ता विमोचिते कर्मणि भुक्तृ संक्षेपेण कर्मणि वृदन्तः कर्मणि भुक्तृ कर्तरि भुक्तृमहं विमुक्तवान् कर्तरि भुक्तृमा विमुक्तवान् विमुक्तः कर्मणि भुक्तृ विमोचिता प्रेरक यदा कृता कारिता गतः गमितः प्राप्तः प्रापितः तद्वत् अत्र विमोचिता जोड़ेगी एकली नहीं सहात्मजा समासः आत्मजेयी सह सहात्मजा आत्मजः पुत्र आत्मजा पुत्री तो सहात्मजा वे नहीं शोभो सहात्मजा आत्मजा भी सह पुत्री सह અને પુત્રી भी सह અર્થત્યમ ગ્રહિતું શક્નુમઃ આત્મજા આત્મજા થશે સહાત્મજા આત્મજેય સહિત અસહાત્મજા દીકરાઓની સાથે ભોક્ષેન સાકમ કુલેન સાકમ વયમ ભવતા હે નાથ ભયા વયમ મુહુઃ વિપદ્ગણા આપત્તિના અગણક આપત્તિઓ અમારી પર આવી પડી ત્યારે તદાની ભવતા વયમ રક્ષિતા હે નાથ रक्षणं कृतं तस्य उदाहरणानि दीयन्ते अग्रिमे श्लोके सप्तमे श्लोके अथवा चतुर्विंशतितमे श्लोके ये क्रम एकથી લઈએ તો 7મો આવે અને 18થી લઈએ તો 24મો આવે चतुर्विंशतितमं पद्यं पुत्र पुत्र त्वया हे नाथ अस्माकं रक्षणं कृतं एक दिव्य रक्षण કર્યું છે આવો ईशान महाग्ने पुरुषाद दर्शना सभाया वनवास रोचना हृदे हृदे सर्वतः सर्वरीत्या वयं रक्षिता चारे बाजूंची रक्षण रक्षणस्य द्विधाः प्रकाराः भवन्ति तेषु प्रकारेषु एकः प्रकारः अस्ति रक्षणम् अभिरक्षणं परिरक्षणं चारे बाजूंची रक्षणं यथा माता पुत्रस्य परिरक्षणं करोति किम औषधम अपेक्षितं रक्षण करे किम वस्त्रं दातव्यं कदा किम भोक्तव्यं
कटुकौशलं दानमपि करणीयं बालकाय रुग्णः अस्ति ज्वरसमागतः ज्वरे आगते सति मधुरौषधं न ग्राह्यं मधुरपदार्थानां भक्षणं न करणीयं माता जानाति अयं शिशुः अस्ति अयं बालकः अस्ति पूर्वं किं करोति माता मधुरौषधं ददाति मीठी दवा पेला पीवड़ा जरा खानतंत्री आम आपर પછી બાજુ બીજી વાટકી હોય ને એમાં થોડું બોલી આપ્યું કટુક ઔષધમ કિંમતં કરોતિ માતા એતાદૃશં કાર્યં બાલક પરિરક્ષણ સ્મરક્ષણ डाक्टर किं करोति औषधं ददाति सूचिका दानं करोति मध्ये मध्ये यदि आवश्यकता ददाति एवम् औषधनाम लेखनं कृत्वा ददाति गृह्णाति प्रातः मध्याह्ने सायं रात्रिसमये शयनात् पूर्वम् इयं परिपाटी अस्ति एकस्य सप्ताहस्य औषधं लिखित्वा डाक्टरः रुग्णेभ्यः ददाति रुग्ण इदं विचारयति तदानीं सप्ताहपर्यन्तं प्रतिदिवसं चतुर्वारम् औषधं ग्रहणीयमस्ति इयं प्रपञ्चः अस्ति एकवारं सर्वदेव भक्षणं करिष्यामि खादि सप्ताहमध्ये ग्रहणीयमस्ति तद् यदि एकस्मिन् दिने एव गृह्यते चेत् तदानीं हानिः वा लाभः हानिः भवति एकमासस्य औषधमस्ति क्वाथः इति उच्यते उकारो क्वाथ आयुर्वेदे क्वाथ इति उच्यते तो एकमासस्य औषधं केवलं वयं सप्ताहे वयं पूर्णं कुर्मः तदानीं लाभो भवति न हानिः भवति शनैः शनैः ग्रहणीयं तद्वत् विषाद भीमसेनाय भोजनं दत्तं विषपानम् आसीत् विषं विषयाः विषादपि भयङ्कराः सन्ति विषस्य विषयाणां च विद्यते महदन्तरम् एकत्र विषयाः सन्ति विषयाः खूब ख्याल આવે ને ખાદ્ય પેય દૃશ્ય પરિધાન ઇત્યાદि વિષયાः અને એક બાજુ વિષમ છે विषस्य तो ग्रहणं करणीयं तदा हस्ते ग्रहणं तदा मुखे स्थापनं तथा तस्य प्रभावः विष्णु का दवा नाम लिए तो क्या असर था मैंने मूषक मारणस्य औषधम् अस्ति किञ्चित् तस्य नामग्रहणं कृत्वा कश्चन मृतः भवति नामग्रहणं मृतः भवति कश्चन न विषयाणां नामग्रहणं मृतः भवति मानवः विषस्य विषयाणां च विद्यते महत् अंतर दोनों में अंतर है विषय ज्यादा परेशान करते हैं और विष को नाम ग्रहण करने कुछ नहीं रहता उक्त्वा मरणं न हो विषयाणां तु स्मरणात् विषयाः स्मरणादपि उपभोक्तं विषं हन्ति विषस्य भक्षणं करणीयं तदानीं तस्य प्रभावः यदि असर પછી થાય विषयाणां स्मरणात् मनसि समागताः विषयाः येषां स्मरणं कृतं स्मरणादेव मानवस्य मरणं भवति याद करोमि और पीवू पड़े काचन सूक्ति वर्तते मरणाय अल्पं विषं ग्रहणीयं भवति जीवनाय बहु विषं पेयं भवति इन्हें के लिए ज़्यादा विष पीना पड़ता है वाग विषम व्यवहार विषम संबंध विषम बहुविधं विषम अस्ति अस्मिन् संसारे तद् संसारस्य इदं विषं पीत्वा जीवनं यापनीयं चेत् घणुं બધું જીવવા માટે વધારે વિષ પીવું પડે મરણાય અલ્પમેવ एकमात्मनं कृत्वा हरिशरणं गतः एकमेव जीवनाय आजीवनं विश्वपानं महाग्नेः वने अग्निप्रज्वलितः लाक्षाभवने अग्निप्रज्वलितः शकुनिमध्यमेन एकस्य स्मरणं भवति पुरुषादर्शनात् पुरुषभक्षकस्य पुरुषस्य दर्शनात् कश्चन पुरुषभक्षकः पुरुषः आगतासीत् तस्मात् पुरुषात् वयं रक्षिताः हे भगवन् त्वया वयं रक्षिताः असत्सभायाः बुद्धनानां सभातः अपि अस्माकं
रक्षणं कृतम् एवं वनवासकृच्छ्रतः कृच्छ्रं दुःखं कष्टं वनवास दुःखतः 12 वर्षपर्यन्तं मया मम पुत्रै साकं वने निवासः कृतः तदानीं हे भगवान् वारंवार शिबिरमध्ये ज्ञापकं होतं नहीं कानि उदाहरणानि के प्रसंगाः मया स्मर्यन्ते हे माधव हे गोविन्द हे मधुविको के प्रसंगाः स्मर्यन्ते कानि प्रसंगान् स्मरेयम् अस्मिन्नेव एकस्मिन्नेव श्लोके महाभारतस्य भव्यकथाः निरूपिताः एक श्लोकમાં કહાની પર ક્યાંય વાત સ્તુતિ સકીતા હોય मृदे युद्धे युद्ध प्रसंगे मृदं युद्धं मृदे नैक महारथीनाम् अस्त्रप्रहारात् शस्त्रप्रहारात् वयं वारंवार युद्धे युद्ध प्रसंगे वयं रक्षिताः यथा कौरवपाण्डवानां मध्ये युद्धम् अभवत् तस्मिन् प्रसंगे भगवान् कृष्णः सारथी जातः अर्जुनस्य कृते सारथी स्वार्थी भवे तदानीम् अस्माकं संसारसकटं विपरीतं भवति उल्टं भविष्याय सारथी स्वार्थी यदा भवेत् विचारणीयम् एवं प्रसङ्गः सारथी स्वार्थी થઈ જાય તો भगवान् अस्माकं संसारसकटस्य स्वार्थी अस्ति कृष्ण तमे अमारा जीवन रचना एक भक्ति करी आपका हे कृष्ण त्वमेव अस्माकं जीवनरथस्य संसारसकटस्य संसाररथस्य त्वमेव सारथि त्वमेव सुता कश्चन सारथि भवति कार्यं शोभनमस्ति तेन सारथिना स्वार्थिना न भवितव्यं प्रलोभनानि बहूनि आगच्छन्ति जीवने कश्चन अस्माकं शत्रुः वर्तते तस्य शत्रोः सञ्चालकः कश्चन मानवः अस्ति तस्य मानवस्य निकटे आवाहनं कृत्वा भवता किं लभ्यते प्रतिमासं 20,000 30,000 50,000 वर्षमध्ये कति भवन्ति 6,00,000पर्यन्तं 10 वर्षात्मके काले 60,00,000पर्यन्तं 10 वर्षानन्तरं प्राप्यते भवता अहम् अधुनैव ददामि तुभ्यम् एतत् कार्यं कुरु स्वार्थी यदा भवति सूतः सारथी वाहनचालकः तदानीं संसारसकटस्य वा श्रेष्ठिनः वा तस्य पालकस्य विनाशो भवति एता मृदे कौरव अनेक महारथस्य अनेकेषां महारथानाम् अस्त्रतः शस्त्रतः प्रहारात् तेषां प्रहारात् वयं मे बालकाः भवता रक्षिता तेन एवं द्रोण्यास्त्रतः अश्वत्थाम्नः ब्रह्मास्त्रतः अपि मम कुलस्य हे नाथ त्वया रक्षणं कृतं पाहि पाहि महायोगिन् देवदेव जगत्पते तत्र वदति श्लोकद्वयेन उत्तराय स्तुति वर्तते गर्भस्थशिशोः रक्षणार्थं माता किं किं न करोति यत् पुराणं केवलं व्याख्यानात्मकं नास्ति इदं पुराणशास्त्राणि यानि सन्ति वैज्ञानिकस्वरूपाणि सन्ति वैज्ञानिकमस्ति गर्भरक्षणीयः अद्य वयं वदामः न पुराणकालात् मह्यं परिपाठे अस्मदीया अस्ति गर्भरक्षणं करणीयं गर्भरक्षणार्थं माता किं किं न करोति सा धावन्ती आगता कृष्णस्य समीपे पाहि पाहि महायोगी देवदेव जगत्पते ततो वयं न पश्येत् यत्र मृत्युः परस्परं मृत्युः यत्र प्रवर्तते जन्ममरणात्मकं चक्रं यत् निरन्तरं चलति तादृशे अस्मिन् संसारे हे नाथ मां पाहि गर्भरक्षणार्थं धावनं कृतम् उत्तरया अयं प्रसङ्गः किं सूचयति अस्मभ्यं विचारयतु
ગર્ભ રક્ષા માટેનો પ્રયત્ન થઈ ચૂકેલા અને કે નથી બેટી બચાવો ને ત્યારે હતું આ જુઓ શ્લોકના વાતો આત્મમાં જ છે પ્રારંભે આવેલા इदं पुराणं प्राचीनतमं वैज्ञानिकरूपमस्ति विज्ञानेन साकं सम्बद्धमिदं पुराणमस्ति खाली भणी લીધાને એનો સંશોધન કરવાનો વિષયો આવે કે આમાં શું બતાવ્યું છે આનું શું કરવાનું છે યોન્યસ્ત્રતઃ અશ્વત્થામનઃ બ્રહ્માસ્ત્રતઃ વયં રક્ષિકાઃ આસ્મો આસ્મો હે હરે रक्षामरी गई यदि भगवान प्रसन्न भवति अस्माकम् उपरि तदा किं याचनीयं का याचना करणीया का यान्त्या करणीया तदपि अस्मिन् अग्रिमे श्लोके पञ्चविंशे श्लोके पञ्चविंशे पद्ये पश्यन्तु किं याचितं कुन्ती मात्रा किं याचितं सुमाग्युं विपदः सन्तु अस्माकम् उपरि विपदः संकटानि कष्टानि बहूनि आगच्छन्तु मागे भगवतः समीपं गत्वा दर्शनसमये वयम् एतादृशं व्याकरणं कुर्मः भगवद्गरे गत्वा हे यार रुकी करी तो बोलिए આપણે બોલીએ કોઈ બોલે જાતના મળી તો કુંતી માત્ર શિક્ષિત अस्मभ्यम् एतदपि याचनीयम् किं कारणमस्ति दुःखे यादृशी स्मृतिः भगवतः जायते अस्माकं जीवने तादृशी स्मृतिः सुखदिवसेषु न जायते दुख में सुमिरन सब करे सुख में करे कोई जो सुख में सुमिरन करे तो दुख करे कोई विपत्ति काले भगवत् स्मरणं यथा अधिकं भवति तथा सुखदिवसेषु सुखसमयेषु भवति श्रावण मासः स्यात् रात्रिकालः स्यात् प्रातः 11:15 रात्रौ वयं गच्छामः यानेन चतुष्चक्रियानेन गच्छामः तदानीम् अस्माकं यानं स्थगितं भवति केनापि कारणेन बंद થઈ ગઈ મેઘલી રાત વરસાદ ચાલુ હોય અને જઈ હનુમાનની ધ્યાન ગુરુસાગર થાય એવું સોફા પર બેઠા બેઠા થાય ખરું વિચારીએ સંકટ સમયે ભગવાન સુનિયતે तादृशी स्मृतिः सुखदिवसेषु अतः कुन्त्या यानितं विपदः संकटानि संकटकाले यदा भगवत्स्मरणं जायते अस्माभिः क्रियते तद् अधिकं तद् प्रेम्णा भवति भावपूर्वकं भवति स्वाद बेटा हम बोलता है मैं बच्चे बोली गया मध्य अन्य क्यों बराबर और संकट समयમાં वयं नाना पण जीव रक्षणार्थं प्राण रक्षणार्थं तो करणीयमेव यदा प्राणसङ्कटस्य समये आगच्छति प्राणानां रक्षणं यदा करणीयं भवति तदा यद्यद्मानवः कथयति कश्चन मानवः तादृशं वयं कर्तुं शक्नुमः अस्माकं तद् विचारधारा कुर्वन्ति भवतः दर्शनं यस्य संकटसमये यादृशं दर्शनं भवतः भवति तस्य दर्शनं किं फलं यत् स्यात् पुनर्भवदर्शनं न स्यात् मम पुनः मुहुः भगवान् संसारस्य दर्शनं न स्यात् अतः पुनर्मुक्तिः पुनः फरीથી દર્શન ફરીથી સંસારમાં આવવું ન પડે એમાં શું થાય મુક્તિ मोक्ष मोक्ष मोह से क्षय मोक्ष जो मोह होना मोह क्या है वर्तमान मोह भविष्य भयं गतेषु काले किं भवति शोकः शोको न रहे भूतकाल न रहे भूतकालस्य शोकः वर्तमानस्य मोह एवं भविष्यकालस्य भयं भवति
शोक मोह भयावह भक्ति भगवतः दर्शनेन भगवत स्मरणेन भगवतः भवात्मकेन कर्मणा त्वं वस्तुनि सिद्धि થાય शोक मोह અને ભય કયાનામ નાશો ભક્તિ કીધું છે શોક મોહ ભયાવહ एकस्य संसार दर्शनं न स्यात् तदर्थम् अस्माभिः किं करणीयं भगवतः समीपे गत्वा विपत् यातनं संकटમાં આનંદ આવે કોઈ આનંદ આવે આનંદ પૂર્તિ આનંદ આવ્યો એનો અર્થ થયો અર્થ ભવતિ સંકટકાલેપી હરિસ્મરણમ યદા સર્વોપી માનવઃ સંકટ સમયે કષ્ટ સમયે હરિસ્મરણમ કરોતિ સુખ સમયે કુર્યાત हरिस्मरणं स्मरणं विपदो नैव विपदः संपदो नैव संपदः विपदे स्मरणं विष्णोः संपन्नारायणस्मृते सा विपद न संपदो नैव मारे नहीं विपत्ति नहीं विपत्ति का हरिस्मरणं विपत्ति संपत्ति का हरिस्मरणं संपत्ति अस्माभिः साकं किमागमिष्यति धनं बध्नाति कश्चन अस्माभिः साकं धनं बध्नाति न वो तो लई जैसे 500 नोट लेके रखी कोई मुंह जैसे मुहूर्त के क्या ये सुवरालंकार कृताः मानवेन शरीरे तेषाम् अलङ्काराणां निष्कासनं करोति न वा अस्माभिः अवलोकितमस्ति यदि ते अलङ्काराः सम्बद्धाः तर्हि मकरमाध्यमेन निष्कास्य सोनालङ्काराः सन्ति बहुमूल्याः अलङ्काराः सन्ति तेषां निष्कासनं कृत्वा पुनर्गमनं कारयति गृहात् गच्छ दर्शनीयमस्ति अवशिष्टानां श्लोकानां पुनः अद्यापि अवसरः लभ्यते अस्माभिः सार्धचतुर्वादनात् 30 आरभ्य सार्धपञ्चवादनम् अन्तिमं सत्रम् एकस्य दिवसस्य अन्तिमेपि व्याख्यानम् एकस्याः कुन्तिसङ्ख्याः भविष्यति तर्हि तेषाम् अवशिष्टानां श्लोकानां रसपानं यदि आनन्द आगच्छति तदानीं भगवती आरती कथा आनंददायी वर्तते पकड़ाई गया એવું નહીં આનંદ આવે ભગવત કથાયા એકમ ફલમ આનંદ સચ્ચિદાનંદ રૂપો ભગવાન હતી અને આનંદસ્ય પ્રાપ્તિય થાસ્ય તથા વયં કર્તુમ ઈચ્છામઃ તે ભગવત કૃપયા અંતિમેપી એકસ્ય દિવસસ્ય અંતિમં વ્યાખ્યાनं તથા વિરામः ताव सर्वेषां शुभं भवतु नमो नमः श्रीमः कार्यक्रमस्य व्याख्यानमस्ति अमृताभोगैः महोदयाना तेषां वयं व्याख्यानस्य श्रवणं कुर्मः तावत् सर्वेषां शुभं भवतु भगवान् श्रीहरिः विरमं